प्रागेवाचार्यपुत्रावृतिनिशमनया स्वीयषट्सूनुवीक्षा काङ्क्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्यतेनार्चितस्त्वं दातुशापात् हिरण्यान्वितकशिपु भवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयथाः पूर्वपुत्रान् मरीचेः श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुग्रहीतु कामो मिथिलां प्रापिततापसैः समेतः गच्छन्द्विमूर्तिः उभयोः युगपन्निकेतं एकेन भूरि विभवैः विहितोपचारः अन्येन तद्दिनभृतैश्च फलौदनाद्यैः तुल्यं प्रसेदितदधात च मुक्तिमाभ्यां भूयो तद्वारवत्यां द्विजतनयमृतिं त्वत्प्रलापानपि त्वं को वा दैवं निरुन्ध्यात् इति किल कथयन् विश्ववोडाप्यसोडाः जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुं परमतमपदप्रेक्षणेनेति मन्ये नष्टा अष्टास्य पुत्राः पुनरपि तव तूपेक्षया कष्टवादः स्पष्टो जातो जनानाम् अथ तदवसरे द्वारकामापपार्थः मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यप्ररोदं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपहृतसुतः सन्निवेक्ष्ये कृशानुं मानी सत्त्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्दानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे याम्यामैन्द्रीं तथान्यः सुरवरनगरीः विद्यया साध्य सद्यो मोघोद्योगप्रतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत् सार्धं तेन प्रतीचीं दिशमतिजविना स्यन्दनेनाभियातो लोकालोकं व्यतीतः तिमिरभरमथो चक्रधाम्ना निरुन्धन् चक्रां शुक्लिष्टदृष्टिं स्थितमथ विजयं पश्य पश्येति वारां पारे त्वं प्राददर्शः किमपि हि तमसा दूरदूरं पदं ते तत्रासीनाम्बुजङ्गादिपशयनतले दिव्यभूषायुधाद्यैः आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गं मूर्तीनामीशितारं परमिह तिसृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमिथक्षेमरूपं युवां मामेव द्वावधिकविवृतान्तर्हिततया विभिन्नौ सन्दृष्टं स्वयमहमहर्षं द्विजसुतान्
न एतं द्रागेतान् इति खलु वितीर्णान् परममून् द्विजायादायादाः प्रणुतमहिमा पाण्डुजनुषा एवं नानाविहारैः जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् नीञ्जानो यज्ञभेदैः अतुलविवृतिभिः प्रीणयन्नेण नेत्राः भूभारक्षेपदम्भात् पदकमलजुषां मोक्षणायावतीर्णः पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजतरारोषितस्त्वं व्यलासीः प्रायेण द्वारवत्याम् अवृतदैतदा नारदस्त्वद्रसार्द्रः तस्माल्लेभे कदाचित् खलु सुकृतनिधिः त्वत्पिता तत्त्वबोधं भक्तानामग्रयायी स च खलु मतिमान् उद्धवस्त्वत्त एव प्राप्तो विज्ञानसारं स किल जनहिताय आधुनास्ते बधर्यां सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्द्रभीतिस्नेहद्वेषानुरागप्रभृतिभिः अतुलैः अश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुः सर्वतः सर्वलोकाः सत्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः नारायण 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 नारायण